अथ नवग्रहमन्त्राः ॐ मा सत्येन रजसा वर्तमानो निवेशयन्नमृतम् अर्चम् च हिरण्ययेन सवितारथेन देवो याति भुवनानि पश्यन्नो अग्न्यम् दोतम् मृणेमहे होतारम् विश्ववेदसौ अस्य यज्ञस्य सकृतौ कद्रुद्राय प्रचेतसे मेधुष्टमायतव्यसे वोचेमसन्तमगुम् हृदे आप्यायस्वसमेतु ते विश्वतः सोमवृष्णयो भवावाजस्य सङ्गते अप्सु मे सोमो अब्रवीदन्तर्विश्वानि भेषज अग्निम् च विश्वशम्भुवमापश्च विश्वभेषजेः गौरीमिमायसलिलादितक्षत्यैकपदे विपदेशाचतुष्पदे अष्टापदे नवपदे बभुवुषे सहस्रा अक्षर परमे व्योवन् अग्निर्मूर्धा दिवक्कगुत्पते पृथिव्या अयम् अपागुम् रेतागुंसि जिन्वते शोना पृथिवी भवानुक्षरा निवेशिने इच्छानः सर्म सप्रथाः क्षेत्रस्य पतिना वयगुम् हितेने वजयामसे गामस्वम् पोष इत्र वासनो मृडा तेदृशे उद्भुज्यस्वाग्ने प्रजागुह्येमिष्टा पूर्ते सगम् त्रिजेथामयम् च पुनः कृण्वग्स्त्वा पितरम् विवानमन्वातागुम् सेत्वैतन्त्वमेतौ इदम् विष्णुरुजक्रमे त्रेथा नितते पदौ समूढमस्य पागुम् सुरे सहस्रशेरुषा पुरुषः सहस्राक्षः सहस्रपात् स भौमिम् विश्वतो वृत्त्वा अत्यधिष्ठद्दशाङ्गुलौ बृहस्पते अतियदर्हो अर्ह आज्युमद्विभाति कृतमज्जनेषु यद्येत यच्छव सत्त प्रजात तदस्मासु द्रविणम् देहि चित्रौ इन्द्रमरुत्वह्य पाहि सोमम् यथा स्यार्याते अपि वस्तुतस्य तव प्रणीति तव सोरसर्मन्नापि वासन्ति कवयस्सु यज्ञाः ब्रह्मजज्ञानम् प्रथमम् पुरस्ताद्विषेमतः सुरुचो वेन आवह स बुद्ध्रियापुपमा अस्य विष्टासदश्च यो निमसदस्य विवः शुक्रन्ते अन्यज्जदन्ते अन्यद्विषुरूपे अहने जौरिवासे विश्वाहि मायावसि स्वधावो भद्राते पोषन्निहरातिरस्तु इन्द्राणीमासु नारिषु सुपत्ने महमस्त्रवौ न ह्यस्यापरञ्जनजरसामरते पतिः इन्द्रम् वो विस्पतस्परिहवामहे जनेभ्यः अस्माकमस्तु केवलः ॐ शमग्निरग्निभिस्करस्तन्नस्तमधुसूर्यः शम्बातो वात्परप अपस्रिधः यमाय सोमगुम् सुनुत यमाय जुहुता अविः यमगुम्हयज्ञो गच्छच्चज्ञदोतो अरङ्कृतः प्रजापतेन त्वदेतान्यो विश्वा जातानि परिता बभूव यत्कामास्ते जुहमस्तन्नो अस्तु वयगुस्याम पतयोरयेणाम् कया नश्चित्र आभुवतो ते सदा वृधस्सका कया षष्टया वृता आयङ्गौ पुष्यरक्कमे दशनम् मातरम् पुनः पितरम् च वयम् सुवः नमो अस्तु सर्पेभ्यो ये के च पृथिवे मनो ये अन्तरिक्षे ये दिवितेभ्यः सर्पेभ्यो नमः केतुम् कृण्वन्न केतवेपेशो मर्या अपेशे शंषद्विरदायधाः ब्रह्मा देवानाम् पदवी कवीनाम् ऋषिर्विप्राणाम् महिषो मृगाणाम् सेनो गृद्रा नागुस्वतिर्वना नागुस्सोमः पवित्र मत्येतिरेभन् सचित्रचित्रम् चितयन्तमस्मे चित्रक्षत्रचित्रतमम् वयोधाम् चन्द्रम् रयिम् पुरवीरम् बृहन्तौ चन्द्रश्चन्द्राभिगृणते यवस्व आदित्याय च सोमाय मङ्गलाय बुधाय च गुरुशुक्रस्य निभ्यस्य राहवे केतवे नमः ॐ शान्तिश्चान्तिश्चान्तिः।